बगलामुखी कवचम्। श्रीगणेशाय नमः। श्रीदेव्योवाच। राज्ञां मण्डलिका देवी बगलोपरि सर्पदाम् सवर्णानां महादेव धनविप्लुतचेतसाम् दुष्टसर्पादिजन्तूनां स्तम्भनं वद शङ्कर। श्रीभैरव उवाच। पुराकृतयुगे देवी वातक्षोभ उपस्थिते महार्णवानामेकत्वे गते क्षोभं भयं ययुः। सेन्द्राः स वैष्णवाः सर्वे सभयं मामुपस्थिताः। शिवशङ्कर रुद्रेश रक्षास्मान् शरणागतान्। महावातादिसंक्षोभ भयादस्मान् महार्णवात्। तच्छ्रुत्वाहं महेशानि कवचं पूर्वनिर्मितम् दत्तवान् सर्वदेवेभ्यो महाभयनिकृन्दनम्। कवचं बगलामुख्याः शिवप्राणप्रदं महत्। पूर्वभस्मासुरत्राशात् भयव्याकुलितः स्वयम् पच्यन्ते तेन मत्प्राणा स्थानरक्ष महेश्वरी। शिवप्राणप्रदं तस्य विश्रुतं रक्षकं वरम्। ध्यानम् मध्ये सुधाब्धिमणिमण्डपरत्नवेद्याम् सिंहासनोपरिगताम् परिपीतवर्णाम् पीताम्बराभरणमाल्यविभूषिताङ्गीम् देवीं नमामि धृतमोद्गरवैरिजिह्वाम्। षट्त्रिंशदक्षरा विद्या बगला पातु मे शिरः। सहस्रारे गुरुः पातु शक्त्या परमयोज्ज्वलः। चिद्रुवा परमा शक्तिर्ललाटं शिवगेहिनी। भ्रूयुग्मं मे महाकाली नेत्रे मे परमेश्वरी। कर्णयुग्मं पीतपुष्प प्रिया मे पातु कपोलयोः। चिबुके परमा शक्तिर्ओष्ठयोः परमा कला। वदनं सकलं पातु परब्रह्मस्वरूपिणी। पीतपुष्पार्चिता कण्ठं स्कन्धौ स्कन्धस्तनप्रदा। पीताम्बरा दक्षभुजां वामे वामाङ्गधारिणी। हृदयं च स्तनद्वन्द्वं नाभिं विश्वस्वरूपधृक्। उदरं दुर्धरा मेऽव्यात् कटिं गन्धर्परूपधृक्। नितम्बौ नमिता देशे देवता जघनं रमा। जङ्घायुग्ममनाधारा जानुनी जन्तुरूपिणी। उरु धर्मपदा मेऽव्यात् गुल्फे गगनरूपधृक्। पादौ तु कूर्मरूपा सा पातु पादाङ्गुलिस्तथा। शिरसः पादपर्यन्तम् पातु मां परमाकला। गणेशरूपिणी मेऽव्यात् आधारं सच्चतुर्दलम्। स्वाधिष्ठानं षड्दलम् पातु मे ब्रह्मरूपधृक्। मणिपूरे दशदले पातु केशवरूपिणी। हृत्पङ्कजं सैव भक्ति विशुद्धं जीवरूपिणी। आज्ञाचक्रे बिन्दुरूपा परब्रह्मकुटुम्बिनी। ब्रह्मरन्ध्रसहस्रारे पङ्कजे स्वच्छरूपिणी। पातु मां परमा शक्तिश्चमरी कुटिलालका। षट्त्रिंशदक्षरा विद्या पीता पीतवपुर्धरा। पीतपुष्पार्चिता पीता नैवेद्यापि बलिप्रिया। सर्वाङ्गे मे शुभा पातु वैरिस्तम्भनकारिणी। ब्रह्मरन्ध्रं तु परमा संसारार्णवतारिणी। मां तारयेन्महादेवी मनोवाञ्छितदायिनी। आज्ञाचक्रे गुरुरूपा महाभयविनाशिनी। सर्वविद्याप्रदा पातु जिह्वां शास्त्रवपुर्धरा। विशुद्धे षोडशदले जीवेश्वरवपुर्धरा। 36 तत्त्वरूपा सा कण्ठस्था मां शिवावतु। हृत्पङ्कजे भवानी सा हृद्यरूपा परात्मिका। स्वकीयान् महाशत्रून् विदारय विदारय। मणिपूरे दशदले महाविष्णुस्वरूपिणी। धारयत्यखिलान् लोकान् महामाया परा तु सा। प्रजापतिस्वरूपेयम् स्वाधिष्ठाने तु षड्दले। सृष्टिस्थितिपरा विद्या मां पातु बगलामुखी। गणेशरूपधृक् पातु ममाधारे चतुर्दले। षोडशस्वररूपेण पातु मां परमाकला। कं खं गं घं तथाङ्गं चं छं झं झं तथावतु। यं टं ठं डं ढं तथाणं तं थं दं धं तथावतु। नं पं फं तु शत्रुभ्यः पीतां मां ध्यानतत्परम्। बं भं मं यं विदारय शत्रुन्मे वाक्स्वरूपिणी। रं लं वं सं तथा सं सं शत्रुर्जिह्वां विदारयतु। मे वाचं मे मुखं जिह्वां सदा रक्षतु रक्षतु। हं लं क्षं सकलं पातु रक्ष मे परमं यशः। प्रणयं स्थिरमायाञ्च तृतीयं कान्तिरूपिणी। या तृतीयस्वरायुग्मं पादाद्यं स्वरपङ्कजम्। द्विस्तृतीयं दक्षनेत्रं सर्वदुष्टबहुश्रितम्। द्वितीयं कीलयेति च तथा बुद्धिं विनाशय। षष्ठ्या वाचं मुखं पदं स्तम्भयाथोऽपि जिह्वया। स्थिरमाया तथा तारं चान्ते वह्निवधुप्रिया। एषा विद्या महाविद्या शत्रुस्तम्भनकारिणी। त्रिधा मन्त्रं तथोच्चार्य सर्वाङ्गे व्यापकं गुरु। जयत्येव न सन्देहः शत्रून् घोरान् महाहवे। कुलालमृत्तिका ग्राह्या वामहस्तेन दीपकम्। कृत्या प्रज्वाल्य तैलेन वाग्रे स्थाप्यं ततो जपेत्। त्रिरात्रे स्तम्भयत्येव शत्रुसेनां महाहवे। गौरवर्णां पीतपुष्पैर्बालां सम्पूज्य वामतः। न्यासान् विधाय तद्देहे जाया योगे जपेन्मनुम्। पीतोपचारैस्तां शक्तिं सन्तुष्य परिवारणात्। वसयत्येव लोकेशं किं पुनः क्षुद्रमानुषम्। वाजस्तम्भनकामस्तु वीरशक्तिं सुवाननाम्। षोडशाष्ट सुवर्णाद्यै अलङ्कृत्य भजन् शिवाम्। सहस्रं मूलमन्त्रं तु जप्त्वा वाचस्पतेरपि। स्तम्भयत्येव परमां वाचं किं पुनः क्षुद्रमानुषम्। वशीकरणकामस्तु बद्ध्वा परिकरं दृढम्। शक्तिलिङ्गोपरि स्थाप्य त्रिसहस्रं जपेन्मनुम्। इन्द्राणीं वसयत्येव किं पुनः क्षुद्रमानुषीम्। मण्डलाधीशं वशीकुर्या चोत्तराभिमुखस्थितः। सुन्दरी षोडशीं शुभ्रां स्वाननां च शुचिस्मिताम्। तत्कुचौ च करे धृत्वा पीताद्यां हसिताननाम्। लिङ्गे संस्थाप्य संचुम्बन् मुखं पीतामनुजपेत्। त्रिसहस्रे महाराजं वसयत्येव नान्यथा। कृष्णाष्टमी समारभ्य यावत् कृष्णचतुर्दशी। नियतं तु सहस्रं च शापानुग्रहसिद्धये। येन केनाप्युपायेन बगला भक्तितत्परः। स्तम्भयेत् सकलान् देवान् वशयत्येव सङ्गरम्। मारयेच्छत्रुसङ्घातम् चालयेत् पर्वतानपि। देवान् स्थापयते चैन्द्रे दृष्ट्वा ज्वरविनाशनम्। स्तम्भितम् चैकधा देवी तत्सकृच्चासकृज्जपन्। एका सा परमा विद्या महाशत्रुविदारिणी। नास्तिके तस्करे दुष्टे मूढे पण्डितमानिनि। न देया दुर्जने विद्या शुभोदयमवाप्नुयात्। सुशीलाय सुदातव्या गुरुभक्तिपराय च। विशुद्धाय महामन्त्र जापिने देयमुत्तमम्। अस्य पार्वती माहात्म्य कवचस्य वरानने। महेन्द्राद्यौरणे वाते प्रलये पर्युपस्थिते। स्तम्भिता जैगधा देवी श्रुत्वा तं सकृज्जपात्। कृत्वा पुरा तु कवचम् जपेन्मन्त्रम् समाहितः। नान्यथा स्तम्भिनी विद्या सिद्धिः स्यादिति निश्चयम्। बगलामुखी कवचम्। बगलामुखी कीलकस्तोत्रम्। ह्रीं ह्रीं ह्रीङ्कारवाणे रिपुदलदलने घोरगम्भीरनादे। ह्रीं ह्रीं ह्रीङ्काररूपे मुनिगणनमिते सिद्धिदे सुभ्रदेहे। भ्रौं भ्रौं भ्रौङ्कारनादे निखिलरिपुघटा त्रोटने लग्नचित्ते। मातर्मातर्नमस्ते सकलभयहरे नौमि पीताम्बरे त्वाम्। क्रौं क्रौं क्रौमी स्वरूपे अरिकुलहनने देहकीले कपाले। हस्रौ हस्रौ स्वरूपे समरसनिरते दिव्यरूपे स्वरूपे। ज्रौं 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 जातरूपे जहि जहि दुरितं जम्भरूपे प्रभावे। काली कङ्कालरूपे हरिजनदलने देहि सिद्धिं परां मे। हस्रां हस्रीं च हस्रीं त्रिभुवनविदिते चण्डमार्तण्डचण्डे। ऐं क्लीं सौं कौलविद्ये सततसमपरे नौमि पीतास्वरूपे। द्रौं द्रौं द्रीं दुष्टचित्तादलनपरिणता बाहुयुग्मात्वदीये। ब्रह्मास्त्रे ब्रह्मरूपे रिपुदलहनने ख्यातदिव्यप्रभावे। ठं ठं ठङ्कारवेशे ज्वलनप्रतिकृते ज्वालमालास्य रूपे। धां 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 धारयन्तीं रिपुकुलरसनां मुद्गरं वज्रपासम्। मातर्मातर्नमस्ते प्रचलखलजनं पीडयन्तीं भजामि। डां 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 डाकिन्याद्यैर्डिमकडिडडिमं डमरुकं वादयन्तीं। वाणीं व्याख्यानदात्रीं रिपुमुखखनने वेदशास्त्रार्थपूताम्। मातश्रीबगले परात्परतरे वादे विवादे जयम्। देहि त्वं शरणागतोऽस्मि विमले देवी प्रचण्डोद्धृते। माङ्गल्यं वसुधासु देहि सततं सर्वस्वरूपे शिवे। निखिलमुनिनिषेव्यं स्तम्भनं सर्वशत्रोः समपरमिह नित्यं। ज्ञानिना हारदरूपम्। अहरहरनिशायां यः पठेद्देवि कीलम् स भवति परमेशी वादिनामग्रगण्यः। कीलकस्तोत्रम्। ॐ।